जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् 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 जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं
प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशम् कास्यपेयम् महाद्युतिम् तमोरिं सर्वपापघ्नम् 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 प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशम् कास्यपेयम् महाद्युतिम्
तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं
कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्
जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं कास्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्